ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 22 श्लोका 2। स्वतः प्रशान्तः अपि स्वतः प्रशान्तः अपि स्वतः प्रशान्तोऽपि स्वतः प्रशान्तोऽपि तत् आहृत आशयः तत् आहृत आशयः तदाहृताशयः तदाहृताशयः स्वतः प्रशान्तोऽपि तदाहृताशयः स्वतः प्रशान्तोऽपि तदाहृताशयः स्वधर्मम् उत्सृज्य स्वधर्मम् उत्सृज्य स्वधर्ममुत्सृज्य स्वधर्ममुत्सृज्य तया समारमन् तया समारमन् स्वधर्ममुत्सृज्य तया समारमन् स्वधर्ममुत्सृज्य तया समारमन् स्वतः प्रशान्तोऽपि तदाहृताशयः स्वधर्ममुत्सृज्य तया समारमन् स्वतः प्रशान्तोऽपि तदाहृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी अधर्मकारी दशमी भवन पुनः दशमी भवन पुनः अधर्मकारी दशमी भवन पुनः अधर्मकारी दशमी भवन पुनः दधौ दधौ भवत्नाम युते सुते भवत्नाम युते सुते भवन्नाम युते सुते भवन्नाम युते सुते रतिं रतिं दधौ भवन्नाम युते सुते रतिं दधौ भवन्नाम युते सुते रतिम् अधर्मकारी दशमी भवन पुनः दधौ भवन्नाम युते सुते रतिम् अधर्मकारी दशमी भवन पुनः दधौ भवन्नाम युते सुते रतिम् स्वतः प्रशान्तोऽपि तदाहृताशयः स्वधर्ममुत्सृज्य तया समारमन् अर्धकारी दशमी भवन पुनः दधौ भवन्नाम युते सुते रतिम् स्वतः प्रशान्तोऽपि तदाहृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन पुनः दधौ भवन्नाम युते सुते रतिम् स्वतः प्रशान्तोऽपि तदाहृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन पुनः दधौ भवन्नाम युते सुते रतिम् स्वतः प्रशान्तोऽपि तदाहृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन पुनः दधौ भवन्नाम युते सुते रतिम्।